हरि चन्दन लगा दीजिए। ओम चन्दनस्य माधुर्यं पवित्रं पापनाशनम् आपदा हरति नित्यं लक्ष्मी तिष्ठति सर्वदा। त्वा गणपतिगं हवामहे, प्रियाणां त्वा प्रियपतिगं हवा, निधिनां त्वा निधिपतिगं हवामहे। वसो मम अहमजानि गर्भधम्म तुमदासि गर्भधम्मः। ॐ श्री गणपतये नमो नमः। आवाहयामि, स्थापयामि, पूजयामि, ध्यायामि, ततो नमस्कारं करोमि। अभिवादिनिवति जज्ञं वस्तुध्यावसुः। ॐ श्री सरस्वती देवी नमः। आवाहयामि, स्थापयामि, ध्यायामि। ॐ भक्ति पुष्पाञ्जलि समर्पयामि, श्रद्धा पुष्पाञ्जलि समर्पयामि, ततो नमस्कारं करोमि। କଲମ କିମ୍ବା ଖଡ଼ି, ଖଡ଼ି ମଥା ଟିକେ ଲଗେଇ ଦିଅ ଏବଂ ଖଡ଼ିରେ ଟିକେ ତା ହାତରେ ଚନ୍ଦନ ଦେଇଦିଅ, ସେ ଚନ୍ଦନ ଖଡ଼ିରେ ଲଗେଇ ଦେଉ। ଓସ୍ମ ବିଷ୍ଣୁ ରୂପ ଇନ୍ଦୁ ଅନ୍ତର୍ମିହିମାନ ଧୀର ଏକପଦିଂ ଦ୍ୱିପଦିଂ ତ୍ରିପଦିଂ ଚତୁଷ୍ପଦିଂ ଅଷ୍ଟାପଦିଂ ଭବାନନ ପ୍ରଥମନ୍ତଂ ସ୍ୱାହା। ଓಂ ଶ୍ରୀ ବିଦ୍ୟାପତିଭି ନମଃ। ଓಂ ଶ୍ରୀ ବିଦ୍ୟାପତିଭି ନମଃ। तस्भ्यः पत्नी सुकृतं पितर्भिः बिभर्तिः अपागं रसेन वरुणोऽनुसामिन्द्र। ॐ श्रद्धे जनयस्तुन्दराजा। ॐ भक्तिपुष्पाञ्जलि समर्पयामि, ततो ନମସ୍କାରं କରୋମି। ଗୁରୁଦେବଙ୍କୁ ପୂଜା କରିବା। ହାତ ଯୋଡ଼ି ନିଅ ଝିଅ, ହାତ ଯୋଡ଼ି ନିଅ। ହାତ ଯୋଡ଼ି ନେଇକି ସିଧା ବସ, କମର ସିଧା କରି। ॐ बृहस्पते अधिजदर्जु अर्हाद्युमनेषु दद्भिः वक्षयस्वः ऋत प्रजात तस्मासु द्रविणं दयिचित्रम् उपयाम गृहीतोऽसि बृहस्पतये पेशते योनि बृहस्पतये त्वा। ॐ श्री गुरवे नमः। आवाहयामि, स्थापयामि, पूजयामि, ध्यायामि, ततो नमस्कारं करोमि। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर, गुरुदेव परं ब्रह्म, तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ତା ହାତରେ। ॐ नमः मयोभाय च, ॐ मयोभवाय च, ॐ नमः शङ्कराय च, ॐ महेश्वराय च, ॐ नमः शिवाय च, ॐ नमः शिवतराय च, नमो नमः शिवतराय च, नमो नमः।